श्रीमात्रे नमः। ॐ ऐं प्रीं श्रीं श्रीमात्रे नमः। ॐ ऐं प्रीं श्रीं श्रीमात्रे नमः। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तामा आवाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम्। अश्वपूर्वां रथमद्यां हस्तिनादा प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्वां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिः सवस्मृच्छोदबिल्वः तस्य फलानि तपसानुदन्तो मायास्तरायाञ्च बाह्या अलक्ष्मीः। उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। च्युत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम्। अभूतेमसमृद्धिं च सर्वान् निर्नुग्धमे गृहात् गन्धद्वारा दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। तामिहोपह्वये श्रियं। श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसः काममाकोतिं वाचः सत्य मशीमहि। पशूनागं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भवकर्दमः। श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवचमे गृहे। नीचदेवीं मातरं श्रियवासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां यःकरिणीं यष्टिं सुवर्णहेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ताम् आवाह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यविन्देयं कामस्वं पुरुषानहम्। यः शुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियं। श्रेयः सम्पद श्रेयः पञ्चदशर्षञ्च श्रीकाम सततं जपेत्। आनन्दः कर्दमश्चैव चिक्लीता इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीरे देवदेवता। पद्मासने पद्मावूरू पद्माक्षी पद्मसम्भवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। आस्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये। पुत्रपौत्रधनं धान्यं हस्तस्याजाविघोरिदं घोरदं प्रजानां भवशी माता आयुष्मन्तं करोतु मां।
चन्द्राभां लक्ष्मीम् ईशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेया सोमं पिबतु वृत्राः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरी दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मदिशो जहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिः स्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रै मणिगणकचित्नैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनी सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौपासमपीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहम् अम्बां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते शक्तुमिवति तरुणा पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्रासका यः सत्यानि जानते भद्रेषां लक्ष्मीर्निहितादिवाचिः प्राणो प्राणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनामविद्यवतु गौरीमिमाय सलिलानि तच्छक्येकपदी द्विपदीशां चतुष्पदी अष्टौपदी नवपदी बभूवशि सहस्राक्षरा परमे व्योमन् हरिः ओम् ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ओं तत्सत्।